इयम् आकाशवाण्याः दिल्ली केन्द्रं संस्कृत सौरभ कार्यक्रमान्तर्गते प्रस्तूयते साक्षात्कार वार्ता। अस्माकं सम्मुखे विद्यते डॉक्टर मीरा द्विवेदी, वार्ताकर्त्री डॉक्टर शशिप्रभा। अद्य अस्माकं मध्ये भारतीय मनीषा संस्कृत साहित्य मर्मज्ञा साहित्याचार्या डॉक्टर मीरा द्विवेदी समुपस्थिता। भवती संस्कृत संसार सारस्य जाज्वल्यमाना स्वर्णिमाभास्ति। भवती संस्कृत भाषां रक्षणार्थं सततं साधनारता भूत्वा संस्कृत साहित्य लेखनं करोति। उक्तं च काव्यशास्त्र विनोदेन कालो गच्छति धीमताम्। अद्य वयं संस्कृत भाषायाः वैज्ञानिकत्वम् इति पक्षे साक्षात्कार वार्ता करिष्यामः। अहं शशिप्रभा प्रणमामि। नमो नमः। महोदया, भवती उपर्युक्त विषये अस्माकं शंका समाधानं करोतु। आधुनिकैः विचारकैः संस्कृत भाषा वैज्ञानिकी मन्यते, तर्हि ज्ञातुम् इच्छामि यत् भाषाया वैज्ञानिकत्वेन किं तात्पर्यम्? अस्तु, मम मते या भाषा युगानुरूपिणी युगस्य आवश्यकताः पूरयितुं शक्नोति, युगानुसारं विकसितं विज्ञानं, प्राविधिकीं, सभ्यतां, व्यवहारं च सम्प्रेषितुं समर्था अस्ति, तथा युगेन सम्बद्धानां विषयाणां कृते च सम्यक् शब्दान् प्रदातुं शक्नोति, सैव भाषा मम मते वैज्ञानिकी इति वर्तते। उचितं। कथं संस्कृतं वैज्ञानिक भाषा मन्यते? प्रायः बहुधा प्रश्नोऽयं भवति संस्कृतस्य वैज्ञानिक भाषा विषये। मम विचारः वर्तते यत् संस्कृत व्याकरणस्य स्वतः परिपूर्णं, तथ्यपूर्णं, नियमबद्धं, तार्किकम् अस्ति। संस्कृत व्याकरणं स्वतः परिपूर्णं वर्तते। अस्याः व्याकरणस्य पूर्णत्वात्, वाक्यविन्यासस्य असन्दिग्धत्वात् इयं वैज्ञानिकी भाषा मन्यते। तथा च अत्र विचाराणाम् अभिव्यक्तिं कर्तुं पूर्णतः निर्विवादत्वं भाषायाः स्वरूपं वर्तते। कतिपयासु भाषासु आदि मध्यान् केचन ध्वनयः प्रयुज्यन्ते, परं नैव उच्चार्यन्ते। परं संस्कृते यद् लिख्यते तदेव पठ्यते। अतः अस्य वैज्ञानिकताम् अधिकृत्य सर विलियम जोन्स महोदयेन उक्तं यत् संस्कृत भाषायाः प्राचीनता या कापि भवतु नाम, परं तस्याः अद्भुता संरचना अस्ति। सा ग्रीक भाषायाः अपेक्षा अधिकं पूर्णं वर्तते, लैटिन् भाषायाः अपेक्षया अधिकं समृद्धं, तयोः द्वयोः अपि अधिकं शुद्धं सुन्दरं च वर्तते संस्कृत भाषा। सुष्ठु भाषितं वैज्ञानिकी भाषा रूपे संस्कृतस्य किं वैशिष्ट्यम्? आम्, संस्कृतस्य वैज्ञानिक भाषा रूपे वैशिष्ट्यं प्रमाणीकर्तुं केचन बिन्दवः विचारणीयाः सन्ति। सर्वप्रथमं तु अस्य व्याकरणम् अनुशासितं वर्तते। तदनन्तरम् इयं भाषा पाणिनीय व्याकरणबद्धा वर्तते। सम्प्रति व्यवहारेषु शास्त्रेषु प्रचलिता संस्कृत भाषा प्राक्काले यथासीत् तद्वत् वर्तमानकालेऽपि वर्तते। अस्य स्वरूपं पाणिनिना मुनिना यद् स्थिरीकृतं तद् अद्यापि वर्तते। संस्कृत भाषा प्राचीन भारतीय व्याकरणज्ञस्य पाणिनेः अष्टाध्यायी इति नाम्नः ग्रन्थस्य नियमेषु प्रतिष्ठिता अस्ति। अतः अत्र सामर्थ्यं वर्तते। अन्यच्च अस्य भाषायाः दक्षता संगणक प्रयोगे अपि दृश्यते। सम्प्रति संगणक व्यवहारे प्रोग्रामिंग काले यद् एल्गोरिथम व्यवस्था अंगीक्रियते, सम्प्रति तस्याः साम्यं वैज्ञानिकैः अष्टाध्याय्याः संरचनया सह गवेषितम्। एतदतिरिक्तम् अत्र ज्ञानस्य विज्ञानस्य संरक्षणम् अपि दृश्यते। प्राचीन काले गणितं, खगोलशास्त्रं, चिकित्साशास्त्रं, भाषाविज्ञानं, दर्शनं, पशुचिकित्सा, पाकशास्त्रं, वास्तुशास्त्रम्, अन्यच्च युद्धशास्त्रं, सैन्यशास्त्रं, विमानशास्त्रं, रसायनशास्त्रम् इत्यादिषु विविधेषु अध्ययनक्षेत्रेषु प्राचीन भारतीय विद्वद्भिः संस्कृत भाषायाः व्यवहारो विहितः। वैज्ञानिक विषयाधृताः अनेके ग्रन्थाः संस्कृते लिखिताः आसन्। अस्य वैज्ञानिकतायाः अपरमपि कारणं वर्तते यद् अत्र ध्वनीनाम् उच्चारणे स्पष्टता दृश्यते। एवम् इयं भाषा वैज्ञानिक प्राविधिक पदार्थानां शब्दावली निर्माणेऽपि क्षमतां धारयति। अतः मम मते
अस्याः वैज्ञानिकत्वं सर्वथा सुस्पष्टं वर्तते। सत्यं कथितं भवत्या उक्तम् अन्या भाषया नवीनशब्दानां निर्माणं कर्तुं शक्यते कथम् इति जिज्ञासा। सुष्ठु वर्तते जिज्ञासा। वस्तुतः संस्कृतभाषायाः परिशुद्धत्वात् व्याकरणिक व्यावहारिक शब्द निर्माण सामर्थ्यवशात् च संस्कृतभाषा नूतन वैज्ञानिक तकनीकी शब्दानां निर्माणेऽपि आदर्श भाषा अस्ति। धातुपसर्ग प्रत्यय मेलनेन सन्धि समासादिभिः शब्दानां संरचना अत्र क्रियते। एतैः कस्यापि विषयस्य भावस्य च कृते नवीन शब्दाः पारिवारिक शब्दाश्च निर्मातुं शक्यन्ते। उदाहरणत्वेन यथा विधि शब्दः अस्ति, वि उपसर्गपूर्वकेन धा धातोः कि प्रत्यय योगेन निर्मितेन विधि शब्देन अनेके शब्दाः निर्मीयन्ते, यथा विधिक, विधिवत्, विधिवेत्ता, विधानं, वैधानिकं, वैधम्, अवैधं, विधायी, विधेयकः इत्यादयः शब्दाः सन्ति। ये अद्यापि विधिशास्त्रे न्यायशास्त्रे विद्वद्भिः प्रयुज्यन्ते। अतिशोभनम्। संस्कृते ध्वनीनामुच्चारण विषय व्यवस्था कथं वैज्ञानिकी। ये मानव शरीर संरचनया परिचिताः सन्ति ते जानन्ति यत् मुखविवरे ध्वनिजनकानि तालुकण्ठ मूर्धादि उपाङ्गानि सन्ति। यैः वायुसंघर्षणेन विविधैः प्रयत्नैः ध्वनयः निस्सरन्ति। संस्कृत भाषायां सर्वाधिक ध्वनयः प्रयुञ्जन्ते। एतेषाम् उच्चारणाय मुखविवरस्य सर्वेषां जिह्वा तालु कण्ठ अधरादि स्थानानाम् उपयोगः भवति। उदाहरणत्वेन अकुह विसर्जनीयानां कण्ठः, ऋटुरुषाणां मूर्धा, इचुयशानां तालु, एदैतौ कण्ठतालु अर्थात् अकारस्य, कवर्गस्य, हकारस्य, विसर्जनीयस्य च उच्चारणस्थानं कण्ठः वर्तते। एवमेव सर्वेषां ध्वनीनां कृते कोऽपि अङ्गः निर्धारितः अस्ति। जनाः संस्कृतं वदन्ति तदा तेषां सर्वे अङ्गाः प्रचलन्ति। एवमेव शरीरस्य प्राथमिक सञ्चारतन्त्रे स्पन्दनं, ध्यानम्, ऊर्जा च सञ्चरति। स्वराणाम् उच्चारणे मुखविवरस्य विवृत संवृताद्यवस्थाभिः एकस्य स्वरस्य ह्रस्व दीर्घ प्लुतादि बहुविध रूपाणि आविष्कृतानि संजातानि। वर्तमान काले तु स्पीच थेरपी वाक् चिकित्सा कृते अपि संस्कृत ध्वनीनाम् उपयोगः क्रियते। अतः संस्कृत ध्वनीनाम् उच्चारण व्यवस्था वैज्ञानिकी इति मे मतं वर्तते। सत्यं महत्वपूर्णं ज्ञानं। किं प्राचीन काले संस्कृते वैज्ञानिक साहित्यं लिखितं न वा? प्राचीन काले यदा संस्कृतं व्यवहारस्य भाषा आसीत्, जनाः सामान्य भाषा रूपेण संस्कृतस्य व्यवहारं कुर्वन्ति स्म, तदा अस्यां प्रभूततमं वैज्ञानिक साहित्यं लिखितम् आसीत्। संस्कृत भाषायां लिखितेषु अनेकेषु प्राचीन ग्रन्थेषु खगोलशास्त्रम् अस्ति, चिकित्साशास्त्रम् अस्ति, अभियान्त्रिकी शास्त्रं वर्तते। एवं च सर्वेषु क्षेत्रेषु उन्नतं ज्ञानम् आसीत्। एते ग्रन्थाः अद्यापि आधुनिक वैज्ञानिकानां कृते प्रेरणया स्वरूपाणि तिष्ठन्ति। सत्यं भाषायां यथा तथ्यं महत्वपूर्णम् इति कस्यापि क्षेत्रस्य उदाहरणं दातुं शक्नोति भवती वा? भाषायां सर्वथा दोषाभावः सटीकता च यत्र महत्वपूर्णाः, अस्य कृते संगणक प्रोग्रामिंग प्रक्रिया अवलोकनीया अस्ति। सम्प्रति अस्यार्थं पायथन, सी, जावा इत्यादिषु भाषासु प्रोग्रामिंग व्यवस्था क्रियते। तत्र सर्वथा दोषराहित्यम् अपेक्षते। टङ्कण दोषः, एवमेव सम्यक् चिह्नानाम् उपयोगः, उद्धरण चिह्नानां प्रयोगः, अत्र किञ्चिदपि कापि त्रुटि भवति सा भावं नश्यति, सम्पूर्ण कार्यक्रमं नश्यति। एवमेव संस्कृते सामर्थ्यं वर्तते यत् सः शुद्धरूपेण अस्मिन् भाषायां प्रोग्रामिंग व्यवस्था कर्तुं शक्यते। अति महत्वपूर्णं ज्ञानं। संस्कृते सन्निहितानाम् उन्नत वैज्ञानिक संकल्पनानां सिद्धान्तानां च प्रमाणीकर्तुं भवती किञ्चित् उदाहरणानि दातुं प्रभवति? अवश्यं दातुं शक्नोमि। यथा वेदाः अस्माकं ज्ञानविज्ञानानाम् आधारभूताः आसन्,
इति नास्ति कापि विप्रतिपत्तिः। तेभ्यः व्यतिरिक्तम् अपि प्राचीनकाले भारतीय ऋषीणां ज्ञानविज्ञानक्षेत्रे महद् अनुसन्धानं कृतमासीत्। अत्र सर्वप्रथमम् अहं सूर्यसिद्धान्तस्य उल्लेखं कर्तुं वाञ्छामि। सूर्यसिद्धान्तः खगोलशास्त्रीय ग्रन्थः अस्ति। अत्र आकाशचारिपिण्डानां, ग्रहाणां, गृहस्थानानां तेषां गतिविषये विस्तृतं ज्ञानम् अस्ति। एवमेव चरकसंहिता, शुश्रुतसंहिता, अष्टाङ्गहृदयम् इत्येताः ग्रन्थाः पारम्परिक भारतीय चिकित्सा व्यवस्थायाः आयुर्वेदस्य आधारभूताः ग्रन्थाः सन्ति। अत्र शरीररचनायाः विज्ञानं, रोगनिदानं, चिकित्साविधयः, चिकित्साशास्त्रस्य विविधशाखाणाम् अत्र चर्चा दृश्यते। शुश्रुतसंहितायां तु जटिल शल्यप्रक्रियायाः विषयेऽपि वर्णनम् अस्ति। एवमेव आर्यभट्टीयं ग्रन्थः अस्ति, यत्र आर्यभट्टेन तत्र गणितशास्त्रस्य, खगोलशास्त्रस्य यत् सूक्ष्मविवेचनं कृतं, यद् अवधारणाः स्थापिता, ताः वर्तमानकाले अपि यथातथ्यं विद्वद्भिः मन्यते। एवमेव वैशेषिकसूत्रम् अस्ति, न्यायसूत्रम् अस्ति यत् तर्कणापद्धतेः एतौ ग्रन्थौ आधारभूतौ स्तः। एवमेव संस्कृते प्रचुराः विषयाः सन्ति, अन्ये बहवः ग्रन्थाः यत्र वैज्ञानिक विषयाणां गंभीरतरं ज्ञानं तत्र सन्निहितं दृश्यते। शोभनानि उदाहरणानि भवति भाषाविज्ञानस्य अन्यस्यापि कस्यचित् वा वैज्ञानिक विषयस्य बोधनाय गंभीरतरस्य संस्कृतग्रन्थस्य नामानि बोधयन्तु अस्माकं श्रोतॄन्। निश्चितम् अनेके संस्कृत ग्रन्थाः सन्ति ये भाषा विज्ञान क्षेत्रे अन्येषु वा वैज्ञानिक विषयेषु गभीरतरं बोधं विकसन्ति। यथा अत्र प्रातिशाख्य ग्रन्थाः, पाणिनीय शिक्षादि ग्रन्थाः, बृहद्देवतादि अनेके ग्रन्थाः सन्ति ये भाषायाः विश्लेषणं कुर्वन्ति। एतेषु यास्कस्य निरुक्तं सविशेषम् उल्लेखनीयम् अस्ति। अयं व्युत्पत्ति भाषा विश्लेषणस्य प्राचीन ग्रन्थः अस्ति। अयं ग्रन्थः वैदिक शब्दानाम् अर्थम्, उत्पत्तिं च अन्विष्य भाषा संरचनायाः विकासस्य च अंतर्दृष्टिं संचारयति। उदाहरणत्वेन यथा आचार्य विषये आचार्यस्य निर्वचनं यास्केन कृतम्। आचार्यः कस्मात्, आचार्यं ग्राहयति, आचारं ग्राहयति, आचिनोति अर्थान्, आचिनोति बुद्धिम् इति रूपेण। एवं समुद्रः कस्मात्, समुद्रवन्ति अस्माद् आपः, समभिद्रवन्त्येनम् आपः, सम्मोदन्ते अस्मिन् भूतानि, समुदुको भवति, समुन्नतीति इत्यादि रूपेण समुद्रस्य निर्वचनं कृतम्। एवमेव आदित्यः कस्मात्, आदत्ते रसान्, आदत्ते भासं ज्योतिषाम्, आदिप्तः भासः, अदितेः पुत्रः इति रूपेण निरुक्ते ये निर्वचनानि प्रदर्शितानि सन्ति, तैः वेदस्य अर्थं ज्ञातुं सारल्यं सञ्जातम्। एवमेव अन्यदपि अस्माकं ग्रन्थे शास्त्राणि वा विद्यन्ते। यथा ईसा पूर्वे 2य शताब्दे भरत प्रणीतं नाट्यशास्त्रं विश्ववाङ्मये रङ्गमञ्चस्य प्रयोगं विज्ञानं परिज्ञातुं बृहत्तमः ग्रन्थः अस्ति। न विश्ववाङ्मये ईदृशं सर्वाङ्ग पूर्णः ग्रन्थः अद्यावधि लिखितः दृश्यते। एवमेव काव्यादर्श, काव्यप्रकाश, साहित्यदर्पणादीनां काव्यशास्त्रीय ग्रन्थानां सुदीर्घा श्रृंखला अस्ति। एतैः ग्रन्थैः काव्यसमीक्षायाः ये मानदण्डाः स्थापिताः सहस्राब्दे प्राक्, ते अद्यापि काव्यसमीक्षायै प्रयुञ्जन्ते। एवमेव चाणक्यस्य लिखितः अर्थशास्त्रम् अस्ति। अत्र ईसा प्राक् शताब्देषु लिखिते अस्मिन् ग्रन्थे राजशिल्पस्य, अर्थशास्त्रस्य, शासनस्य च विविधाः विषयाः विस्तरेण वर्णिताः सन्ति। एवमेव मयदानवस्य मयमतं, विश्वकर्मणा प्रणीतं वास्तुशास्त्रं, शिल्पशास्त्रम् इत्येते ग्रन्थाः वास्तुकलायाः, नगर नियोजनस्य, भवन निर्माणस्य वैज्ञानिक बोधं विकसन्ति। पिङ्गल विरचितः छन्दशास्त्रस्य ग्रन्थः पिङ्गलसूत्रम्, पालकाप्य रचितः गजविद्यायाः ग्रन्थः, नकुल विरचितः शालिहोत्र नामकः अश्वविद्या ग्रन्थः, एवं अनेके ग्रन्थाः सन्ति ये अस्माकं वैज्ञानिक साहित्यं, वैज्ञानिक बोधं संरक्ष्य अद्यापि दृश्यन्ते। सम्प्रति भवन्तः श्रूयमाणः आसन् साक्षात्कारवार्तां, यस्य विषयः आसीत् संस्कृत भाषाया वैज्ञानिकत्वं। वार्तायां भागं डॉक्टर मीरा द्विवेदी महाभागा या महाभागाया सह वार्ताकर्त्री आसीत् डॉक्टर शशि प्रभा। सम्प्रति कार्यक्रमः पूर्णताम् अभजत्।